नमस्कार मित्रों, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। मित्रों, मेरे चैनल पे यदि आप पहली बार आए हों तो मेरे चैनल को आप सब्सक्राइब लाइक कर लें, जिससे कि गुरुजनों का विशिष्ट व्याख्यान, शास्त्रों का पंक्तिशः अध्ययन का वीडियो जैसे ही हम अपलोड करें वो तत्क्षण आपको नोटिफिकेशन के रूप में प्राप्त हो जाए। अपने इष्ट मित्रों को भी वीडियो शेयर करें जो संस्कृत अनुरागी हैं, जो विश्वविद्यालय महाविद्यालय के जो छात्र हैं, उन सबको, जो प्रतियोगी छात्र हैं, सबको इस अधिक से अधिक लोगों के पास लाभ मिले। मित्रों, आज के जो विशिष्ट वक्ता हैं, उस विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल की तरफ से, अपने पूरी टीम की तरफ से उनका हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए मित्रों, हम चलते हैं एक विशेष व्याख्यान की तरफ। धन्यवाद मित्रों। नमस्कारः। अद्य सरल संस्कृत संभाषणस्य महत्त्वम् आवश्यकता च इति विषयं स्वीकृत्य द्वितीयदिने अहम् आगतः। पूर्वं सङ्कल्पम् अहं वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अहं सर्वेषां संस्कृत शौर्यं ग्रुप् मध्ये ये केऽपि श्रोतारः सन्ति, तेभ्यः सर्वेभ्यः नमस्कारः। सरल संस्कृत पार्ट 2 द्वितीय भागः। तस्मात् पूर्वम् एकं लघुगीतं कृत्वा आरम्भं करोमि। बहु लघुगीतमस्ति। यथा एतस्य अनिवार्यता अपि अनुभूयते, तस्य अनुभवम् अहं करोमि। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने, जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा, ज्ञान जलागति सारा, छल छल कल कल प्रवहतु दिशि दिशि, पावन संस्कृत धारा। छल छल कल कल प्रवहतु दिशि दिशि, पावन संस्कृत धारा। गतदिने वयं ज्ञातवन्तः भाषा नाम सर्वासां भाषाणां मुखद्वयं भवति, सरलं प्रौढं च। और व्यवहारिकं यद् भवति तत् सरलं भवति, साहित्यिकं यद् भवति तत् किञ्चित् प्रौढं भवति। वस्तुतः सरलम् इति किमर्थम् इति केचन प्रश्नान् अपि कुर्वन्ति। सरलं किमर्थं? संस्कृतं तो समीचीनं, किन्तु सरलं संस्कृतं किमर्थम् इति केचन प्रश्नान् कुर्वन्ति। तर्हि तस्य उत्तरं भवति, जनमानसे संस्कृतं सरलम् इति भावनिर्माणम् अस्माभिः करणीयं। तेषां भावनिर्माणाय नाम केवलं संस्कृतज्ञाः सन्ति, तेषां पुरतः वयं संस्कृतं वदामः तर्हि समाजे बहु कुतूहलं न भवति।
तथा च शिखां संस्थाप्य धौतवस्त्रं धृत्वा करांशुकं धृत्वा यदि वयं संस्कृतं वदामः तर्हि अपि समाजे बहु कौतूहलं न भवति। किन्तु यदि कश्चित् रिक्षाचालकः वा कृषकः वा संस्कृतं कदापि न पठितवान् तादृशः जनः यदि संस्कृतं वदति अथवा बालकः वा तर्हि समाजे तस्य प्रभावः भवति। अतः अस्माकं भाषा अतीव सरला स्यात्। पाण्डित्यप्रदर्शनस्य आवश्यकता नास्ति। व्यवहारिक भाषायां बहु समासयुक्तं संधियुक्तं वदनस्य अनिवार्यता नास्ति। यथा अहं बहुवारं प्रवासं करोमि, तत्र कश्चित् तत्र यदि पाण्डित्यप्रदर्शनं कुर्मः तर्हि सः अस्माभिः सह भिन्नरूपेण अपि व्यवहारं कर्तुम् अर्हति। कश्चित् रिक्षाचालकः गच्छति, तं यदि वयं वदामः भो त्रिचक्रचालकः भवान् मां नयतु चतुष्पथपर्यन्तं, सः पूर्वं तो चिन्तयति, सः कम् आह्वयति, कश्चित् अन्यः जनः तु नास्ति यं सः आह्वयति। कदाचित् सः जानीयात्, तस्य मनसि विचारः आगच्छति माम् एव आह्वयति, तर्हि सः चिन्तयति एषः न जाने कः अस्ति, सः किञ्चित् त्वरया इतोपि वेगेन पलायनं कर्तुं शक्नोति। तर्हि यदि तत्र किञ्चित् स्वशब्देषु सरलता आनेतव्या, किञ्चित् बट्लर् संस्कृतस्य अपि प्रयोगं कर्तुं शक्नुवन्ति तस्य अवगमनाय। यथा ए रिक्शा वाले भैया किञ्चित् शृणोतु, थोड़ा ये चतुष्पथपर्यन्तं, ये चौराहा चतुष्पथपर्यन्तं नयति, पूर्वं चौराहा वक्तव्यम् अनन्तरं चतुष्पथपर्यन्तं मां नयति चलति किम्, किञ्चित् अभिनयः किञ्चित् चलति किम् इति यदि वयं वदामः तर्हि सः सहजतया नेतुं शक्नोति। किन्तु भवान् यदि कर्मणि प्रयोगे तत्र वार्तालापं कर्तुं प्रयासं करोति, अनन्तरं पूर्णसंस्कृतं, तर्हि कदाचित् सः पलायनं करिष्यति। अनन्तरं सः चिन्तयति न जाने कीदृशः जनः लब्धः अस्ति। अतः अस्माकं पुरतः जनः कीदृशः अस्ति तदनुसारम् अस्माभिः शब्दानां चयनविषये किञ्चित् चिन्तनं करणीयं। किञ्चित् बट्लर् संस्कृतं वक्तव्यं चेत् वक्तुमर्हन्ति, तत्र क्लेशः नास्ति। किन्तु न मया तो न अहं तो पूर्णतया संस्कृतेनैव वदिष्यामि, सन्धियुक्तं समासयुक्तमेव वदिष्यामि, तर्हि कदाचित् सामान्यजनानां कृते बहु काठिन्यं भवति, समाजः अङ्गीकारं न करोति। तथा च द्वितीयकारणं समाजे संस्कृतस्य स्वीकार्यता। अहं रिक्षाचालके एवं गच्छन् आसं रिक्षायां, तर्हि दूरभाषां संस्थाप्य अहं वार्तालापं कुर्वन् आसम्। अनन्तरम् अहं तं पृष्टवान्, भैया दिन भर में कितना पैसा कमाना करोति। पूर्वं तो सः पृष्टवान् आप संस्कृत में बातचीत करोति, वार्तालापं करोति इति हिंदी भाषया सः पृष्टवान्। अहं उक्तवान् आं संस्कृतेन। तर्हि सः बहु कौतूहलेन वदति, आनन्देन वदति, अहमपि पञ्चमी षष्ठी कक्षायां रामः रामौ रामाः इति पठितवान् आसम्। इदानीं चिन्तयतु, 10-20 वर्षाणि किञ्चित् यत्किञ्चित् पठितवान् आसीत् तस्य स्मरणम् अभवत् यत् अहमपि पूर्वं संस्कृतं पठितवान् अस्मि। अनन्तरं तस्य मनसि
एषः विचारः आगतः, नाम पूर्वतनकालं स्मृतवान् सः, अहमपि संस्कृतं वक्तुं शक्नोमि इति विचारस्य उत्पादनं, तस्य स्वीकार्यता। केवलं संस्कृतज्ञाः एव आचार्याः अथवा संस्कृतछात्राः एव संस्कृतेन वदन्ति तर्हि समाजे बहु परिवर्तनं न आगच्छति। तेषां मनसि विचारः आगच्छति, एषः तु न्यूनात् न्यूनं 10-20 वर्षाणि गुरुकुलेषु अध्ययनं कृतवान् स्यात्, शिखां संस्थाप्य पुस्तकं स्वीकृत्य रटनं कृतवान्, अतः सः संस्कृतेन वक्तुं समर्थः। किन्तु यदि भवान् तदनुगुणं संस्कृतशब्दानां प्रयोगं करोति तर्हि तस्य मनसि भावजागरणं भवति। यदि सरलसंस्कृतेन वदति, कदाचित् भवान् प्रौढशब्दानां प्रयोगं करोति, सः भवता सह वार्तालापमपि न करिष्यति, कृषकः भवेत् वा रिक्षाचालकः भवेत् या कोऽपि इतरजनः। किन्तु यदि सः अवगच्छति तर्हि निश्चयेन सः पृच्छति, रेलयाने वा यत्र कुत्रापि, अहं तु गमनागमनं करोमि, यदि सहजतया तेषाम् अवगमनं भवति ते पृच्छन्ति, आप संस्कृतं बोल रहे हैं ना, संस्कृतम् एतावत् सरलम् अस्ति वा इति मनसि विचारः आगच्छति, ते प्रश्नान् कुर्वन्ति। पुनश्च सरलसंस्कृतं किमर्थं, तर्हि संस्कृतपाठानां सोपानक्रमेण लेखन अभ्यास भाषाभ्यासस्य कठिनतायाः निवारणाय, पुनः भाषायाः मुख्यप्रयोजनं नाम विचार अभिव्यक्ति, विचाराणाम् आदानप्रदानं। यदि मम भाषा तादृशी अस्ति यः पुरतः विद्यमानः अवगन्तुं न शक्नोति तर्हि मम वदनस्य प्रयोजनं नास्ति। केचन एकमेव शब्दं भिन्न अर्थ, एकः एव शब्दः अस्ति किन्तु किञ्चित् पाण्डित्यप्रदर्शनं कुर्वन्ति, यथा व्यजनम् अस्ति। इदानीम् अस्ति है इति शब्दस्य प्रयोगः करणीयः चेत् एकवारं यदि सः वाक्ये आगच्छति अस्ति तर्हि द्वितीयवारं सः अस्ति शब्दस्य प्रयोगं न करोति, द्वितीयवारं विद्यते वर्तते, व्यजनं वर्तते, पुनः भूयते इत्यादि भिन्न भिन्न प्रयोगान् कुर्वन्ति। इदानीं यः श्रोता अस्ति, यः शृणोति, सः एकवारम् अस्ति श्रुतवान्, द्वितीयवारं वर्तते श्रुतवान्, तृतीयवारं भूयते श्रुतवान्, तर्हि तस्य अवगमनं न भवति। किन्तु भवान् पञ्चवारम् अस्ति अस्ति व्यजनम् अस्ति, पुष्पाधानी अस्ति, घटी अस्ति, नासिका अस्ति, नेत्रम् अस्ति इति वदति, तर्हि सः मनसि यः कोऽपि स्यात् सः अवगन्तुं प्रयत्नं करोति, ओ नाक है, कान है, पंखा है। किन्तु भवान् भिन्न भिन्न क्रियापदानां यदि तस्मिन् अर्थे प्रयोगं करोति तर्हि तस्य कृते क्लेशः भवति। अतः एकस्मिन् अर्थे एकस्य एव क्रियापदस्य वा एकस्य एव शब्दस्य वा प्रयोगः करणीयः, वारं वारं प्रयोगः करणीयः। पुनः चतुर्णामपि भाषाकौशलानाम् अभ्यासाय, भाषायाः कौशलानि भवन्ति। यदि भवान् सरलसंस्कृतेन वदति तर्हि यानि 4 कौशलानि भवन्ति, तेषु प्रथमं कौशलमस्ति श्रवणं। भवान् यदि सरलतया वदति, सरलतरां भाषां वदति, सरलतमां भाषां वदति, तर्हि पुरतः यः कोऽपि स्यात् सः श्रोतुं प्रयत्नं करिष्यति। और यदि श्रोतुं प्रयत्नं करिष्यति तर्हि तस्य विचारपरिवर्तनम् अपि भविष्यति। अतः 4 कौशलेषु प्रथमं नाम श्रवणं, प्रथमं श्रवणं, द्वितीयं भाषणं, तृतीयं पठनं, चतुर्थं लेखनम्। इदानीं केचन पृच्छन्ति, वदन्ति अपि, अहं विद्यालये पाठयामि किन्तु छात्राः न अवगच्छन्ति।
आरंभे किंचित क्लेशः स्यात्। अहं वदामि पुरतः जनान् दृष्ट्वा अस्माभिः शब्दानां चयनं करणीयं। किंचित् वट्लर् संस्कृतस्य प्रयोगं कर्तुं शक्नोति। न्यूनात् न्यूनं सः क्रियापदं तु शृणोति। अहं मन्दिरं गच्छामि इत्यस्मिन् स्थाने भवान् मैं मंदिर गच्छामि वदतु, का समस्या अस्ति? न्यूनात् न्यूनं तस्य श्रवणं गच्छामि क्रियापदस्य तु भवति। मम आशयः अस्ति पुरतः विद्यमानं जनं दृष्ट्वा अस्माभिः शब्दानां चयनं करणीयं, प्रादेशिकशब्दानां चयनं करणीयं। प्रायः अन्यभाषासु बहु परिवर्तनम् आगतं, किन्तु संस्कृते कश्चित् किञ्चिदपि दोषं करोति चेत् जनाः तस्य पादकर्षणं कुर्वन्ति। कथं दोषम् उच्चारितवान्, किमर्थं दोषम् उक्तवान्, तस्य प्रोत्साहनं करणीयं। दोषस्य उपरि छिद्रान्वेषणं न करणीयं। हाँ, तस्य दोष परिमार्जनाय तेन प्रयासः करणीयः, किन्तु कश्चित् दोषं कृतवान् तर्हि तस्य दोषस्य उपहासः करणीयः इति अस्माकं समाजे किञ्चित् प्रचलनम् अस्ति, संस्कृतक्षेत्रे अधिकं। तद् वस्तुतः न स्यात्। अहं पश्यामि कश्चित् समाजे बहवः जनाः सन्ति संस्कृत अनुरागिणः, ये जनं दृष्ट्वा किञ्चित् वदन्ति, किन्तु कश्चित् ज्ञाता वदे कथं संस्कृतं नाशयति भो, नाशयति न। समाजे एवं जनाः वदन्ति। यथा संस्कृतभारत्याम् आरम्भकाले अहं गतदिनेपि उक्तवान्, यदि पर्वतस्य आरोहणं करणीयं तर्हि अस्माकं शिरसि भारः यावत् न्यूनः भवति तावद् वेगेन वयं पर्वतस्य आरोहणं कर्तुं शक्नुमः। आवश्यकता तु सर्वविध वस्तूनाम् आवश्यकता भवति। शयनस्य कृते शय्या आवश्यकी, डर्लभ गद्दा तल्पः आवश्यकः, भोजनस्य कृते भिन्न भिन्न व्यञ्जनानि आवश्यकानि। किन्तु पर्वत शिखर पर्यन्तं यदि गन्तव्यं तर्हि एतत् सर्वं स्वीकृत्य गन्तुं न शक्यते। तद्वदेव संस्कृत संभाषणे गतिः स्यात् इति वयं यदि चिन्तयामः तर्हि सुबन्तेषु तिङन्तेषु अस्माभिः आरम्भे किं किं स्वीकरणीयं, किं किं किञ्चित् दूरे स्थापनीयः। उदाहरणार्थं महिलानां समीपे बहुविध आभूषणानि भवन्ति, बहूनि आभूषणानि भवन्ति, किन्तु ताः महिलाः प्रतिदिनं तानि आभूषणानि न धरन्ति, विशिष्ट उत्सवेषु धरन्ति। यथा विवाह उत्सवः स्यात् अथवा दीपावली उत्सवः स्यात्, एवं भिन्न भिन्न उत्सवाः ये भवन्ति, तस्मिन् सन्दर्भे ताः आभूषणानि धरन्ति। नो चेत् तानि आभूषणानि सङ्गृह्य कुत्रचित् व्यवस्थितं स्थापयन्ति, कपाटिकायां वा वित्तकोशे वा कुत्रापि। तद्वत् संस्कृते अपि अस्ति। केचन वदन्ति भवन्तः द्विवचनस्य प्रयोगं न कुर्वन्ति, मध्यमपुरुषस्य प्रयोगं न कुर्वन्ति। एतादृशः दुष्प्रचारः। वस्तुतः तस्य त्यागः नास्ति, किन्तु अहं यथा उक्तवान् पर्वत आरोहणसमये यथा अस्माकं कृते केवलं वायु अत्यन्तम् अनिवार्यं, तथा च किञ्चित् वस्त्रं, सुपाच्य भोजनं, सत्तु सदृशं सामान्य भोजनं स्वीकृत्य यदि वयं पर्वतस्य आरोहणं कुर्मः चेत् शीघ्रातिशीघ्रं कर्तुं शक्नुमः। यदि भवान् सोफा दर्लभ गद्दा अनन्तरं शय्या अनन्तरम् उपाधानं भिन्न भिन्न व्यञ्जनानि एवं सर्वं स्वीकृत्य आच्छाद्य यदि आरोहणं कर्तुं भवान् प्रयत्नं करिष्यति तर्हि वेगः अपि न्यूनः भविष्यति, कदाचित् भवान् तस्मिन् कर्मणि सफलः अपि न स्यात्। तर्हि अस्माभिः यथा सुबन्त
पाणिनिः वदति वाक्ये शुबन्त तथा च तिङन्त द्वयं मिलित्वा वाक्यनिर्माणं भवन्ति। सुबन्तानां प्रयोगान् वयं कुर्मः, तिङन्तानां प्रयोगान् कुर्मः। तर्हि सुबन्तेषु यथा अहम् एकं शब्दं स्वीकरोमि, यथा चिन्तयन्तु अहं वदामि बालकः इति, बालकः इति लिखित्वा अहं यदि स्थापयामि तर्हि बालकशब्दं दृष्ट्वा कस्य कस्य विषयस्य ज्ञानं भवति। सामान्यरूपेण बालकः इति यदि शब्दं पश्यामः तर्हि तस्य लिङ्गज्ञानं भवति, नाम पुल्लिङ्गम् अस्ति। तस्य वचनज्ञानं भवति, नाम एकवचनम् अस्ति वा द्विवचनम् अस्ति वा बहुवचनम् अस्ति इत्यस्यापि ज्ञानं भवति। पुरुषः ज्ञायते, प्रथमपुरुषः अस्ति वा मध्यमपुरुषः अस्ति वा उत्तमपुरुषः अस्ति। विभक्तिः ज्ञायते, नाम विभक्तेः ज्ञानं भवति। नाम एकं शब्दं दृष्ट्वा एतेषां ज्ञानं भवति। इदानीम् एकं शब्दं स्वीकृत्य यदि वयं चिन्तनं कुर्मः चेत् बालकः बालकौ, बालकाः बालकं, बालकौ बालकान्, एवं सम्पूर्णशब्दानां यदि गणनां कुर्मश्चेत् अस्माकं शिरसि 21 kg परिमितं भारः भवति। 21 किलो भार, 21 रूप्यकाणि भवन्ति, अथवा केचन 24 वदन्ति सम्बोधनं स्वीकृत्य। तु न्यूनात् न्यूनं सप्तविभक्तीन् यदि वयं स्वीकुर्मः तर्हि 21 kg भारः तु अस्माकं शिरसि आगतः एकं शब्दं स्वीकृत्य। तर्हि लिंग इत्यादिषु वयं त्रिषु लिङ्गेषु अपि पाठनं कुर्मः, तत् अत्यन्तम् अनिवार्यं। भवान् पुल्लिङ्गं केवलं ज्ञातुं प्रयत्नं करोति तर्हि कार्यं संस्कृतसम्भाषणस्य न चलिष्यति। वचनं केवलं द्विवचनस्य आरम्भकाले यदि प्रयोगं न कुर्वन्ति तर्हि भवतः कार्यं सम्भवति। तस्य स्थाने किं करणीयम् अहम् अग्रे विवरणं करिष्यामि। पुरुषः, त्रयः पुरुषाः भवन्ति, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। तत्र मध्यमपुरुषस्य यदि आरम्भे प्रयोगं न कुर्मश्चेदपि अस्माकं कार्यं चलिष्यति। विभक्तिः, सप्तविभक्तिषु सर्वेषाम् अनिवार्यता नास्ति। नाम यथा चतुर्थी विभक्ति अस्ति तस्य स्थाने कृते प्रयोगं कर्तुं शक्नोति, तस्य अर्थः आगच्छति, तस्य भावः आगच्छति। तथैव पंचमी विभक्तेः स्थाने तस् वा तसिल् प्रयोगं करोति तर्हि तस्य अर्थः आगच्छति, तत्र सरलता अपि आगच्छति। गतदिने अहम् उक्तवान् आसम्, अस्माभिः सरलं तु करणीयं, किन्तु सरलीकरणं न, सरलम् एव अस्माकम् अभीष्टं, नाम अस्माकं हार्दिकी इच्छा, न तु सरलीकरणं। सरलीकरणं नाम नियमस्य शिथिलीकरणं। पाणिनिनियमविरुद्धौ एव विद्यमानानि यानि कार्याणि सन्ति तस्यैव नाम सरलीकरणम्। अस्माभिः सरलीकरणं न करणीयं, सरलं करणीयं। यथा अहम् उक्तवान्, इदानीम् 21 kg भारः अस्माकम् उपरि अस्ति, तर्हि सुबन्तम् अहं स्वीकृतवान्, तर्हि बालकः बालकौ, बालकाः बालकं, बालकौ बालकान्, एवं यदि स्वीकुर्मश्चेत् द्विवचनम् अहम् उक्तवान्। आरम्भे अस्माभिः यदि वयम् आरम्भे प्रयोगं न कुर्मः तर्हि अपि अस्माकं कार्यं चलिष्यति। तर्हि 7 kg तु एवमेव न्यूनम् अभवत्। 21 मध्ये 7 माइनस् करोति, न्यूनं करोति, तर्हि 4
14 kg भारः। तर्हि यदि द्विवचनस्य प्रयोगः करणीयः चेत् कथं करणीयः? यथा द्वौ बालकौ गच्छतः, तस्य स्थाने अतीव सरलं भवति बालकद्वयं गच्छति। द्वे बालिके गच्छतः, अत्र भवान् यदि विशेषणं जानाति, सर्वनाम शब्दानां भवता ज्ञानम् अस्ति, संख्या शब्दानां ज्ञानम् अस्ति, तर्हि तु भवान् सम्यक्तया वक्तुं समर्थः भवितुं शक्नोति। नो चेत् जनाः दोषान् कुर्वन्ति। सर्वोत्तमः अधिकः दोषः कुत्र भवति? विशेषणे। तु द्वे बालिके गच्छतः, द्वे भगिन्यौ गच्छतः, तस्य स्थाने यदि बालकद्वयं गच्छति, बालिकाद्वयं गच्छति, भगिनीद्वयं गच्छति, लेखनीद्वयम् अस्ति, हस्तद्वयम् अस्ति, पादद्वयम् अस्ति, अश्वद्वयं गच्छति, गजद्वयं गच्छति, बिडालद्वयं गच्छति, महिलाद्वयं गच्छति, पुरुषद्वयं गच्छति, अतीव सरलम्। तथा च पाणिनि द्वारा यः नियमः निर्धारितः अस्ति तस्य विरुद्धमपि नास्ति। सरलमस्ति किन्तु सरलीकरणं नास्ति। अस्माभिः सरलं करणीयं, सरलीकरणं न। अतः 21 kg अस्ति, तत्र 7 यदि भवान् माइनस् करोति, न्यूनं करोति, तर्हि 14 kg अस्माकं भारः न्यूनः अभवत्। तथैव यदि तत्र प्रथमा विभक्ति अनिवार्या अस्ति, तत्र भवान् किमपि न्यूनं कर्तुं न शक्नोति, आरम्भे वा यदा कदापि वा, तत्र अनिवार्यमेव अस्ति, तस्य आवश्यकता भवत्येव। किन्तु द्विवचनेन विना भवता कार्यं चलिष्यति, तत्र बाधा न आगच्छति इति निश्चितमस्ति। पुनः च द्वितीया विभक्ति कर्म अस्ति, तस्य प्रयोगः आवश्यकः। तृतीया तस्यपि। चतुर्थी मध्ये किञ्चित् अस्ति, यथा रुच्यर्थे इत्यादिषु प्रयोगं भवान् कर्तुं न शक्नोति कृते, किन्तु दानार्थे इत्यादिषु यत् प्रयोगः अस्ति तत्र कृते, यथा बालकाय मोदकं ददाति, माता बालकाय मोदकं ददाति, तस्य स्थाने माता बालकस्य कृते मोदकं ददाति इति भवान् व्यवहारे वक्तुं शक्नोति। तत्र दोषः नास्ति, तत्र पाणिनि नियम विरुद्धमपि नास्ति, सरलमस्ति, सरलीकरणं नास्ति। तथैव तर्हि अत्र रूपद्वयं बहिरभवत्। चतुर्थी मध्ये एकवचनं बहुवचनं, तर्हि अत्र 14 मध्ये 2 माइनस् करोति चेत् 12। पुनः पंचमी, तत्र किञ्चित् यः संस्कृतं न पठितवान्, कदापि सामाजिकः अस्ति, शीघ्रं संस्कृतं पठितुं वक्तुं च इच्छति, तर्हि पंचमी मध्ये अपि किञ्चित् अस्माभिः एतादृश प्रयोगान् कृत्वा सरलं कर्तुं शक्यते। यथा यदि वाक्यं वदामि, अहं देहल्याः नद्याः जलम् आनीतवान्, नद्याः जलम् अस्ति, उभयत्रपि पंचमी षष्ठी मध्ये नद्याः एव भवति। नद्याः जलम् आनयति और नद्याः जलम् अस्ति। यदि सम्यक् ज्ञानम् अस्ति सः तु ज्ञातुं शक्नोति, किन्तु सामान्यजनानां कृते क्लेशः। नदीतः जलम् आनयति यदि वदति, तर्हि सः सम्यक् नदी से पानी लाता है। नो चेत् नद्याः जलं किञ्चित् क्लेशः, यतो हि पंचमी षष्ठी उभयत्रपि नद्याः एव भवति। तन्नदीतः देहलीतः आगच्छति, प्रधानमन्त्री देहलीतः आगच्छति, देहल्याः आगच्छति, काश्याः आगच्छति इति कथनेन किञ्चित् क्लेशः भवति, किञ्चित् सन्देहः भवति। सामान्यजनां संस्कृतज्ञानां तु न भवति, किन्तु सामान्यसामाजिकानां विषये
यदि वयं चिन्तयामः, यतोहि अस्माभिः समाजं प्रति संस्कृतं नेतव्यं, केवलं संस्कृतज्ञानां कृते संस्कृतं न, सरलं नाम सामाजिकानां कृते। पुनश्च तर्हि अत्र रूपद्वयं यदि न्यूनं कुर्मः तर्हि 10 kg। इदानीं वयं चिन्तयामः 10 kg कुत्र 21 kg अस्माकं शिरसि भारः आसीत्, कुत्र केवलं 10 किलो 10 kg परिमितं भारः अस्माकं शिरसि अस्ति। इदानीं 21 kg भारं स्वीकृत्य वयं शीघ्रं धावनं कर्तुं शक्नुमः अथवा 10 kg भारं स्वीकृत्य वयं शीघ्रं धावनं कर्तुं शक्नुमः। सर्वदा एतेषां त्यागः करणीयः इति नास्ति। अहं वारं वारं वदामि, यथा एकम् उदाहरणं वदामि अहं, कदाचित् बहूनां मनसि सन्देहः जायते, सन्देहः भवति द्विवचनस्य त्यागः पुनः किमर्थं तत्र स्थाने द्वयं सरलं भवति, पुनः चतुर्थी विभक्ते किञ्चित् त्यागः तु सर्वदा निमित्तं त्यागः न करणीयः अस्ति। भवतः एकवारं यदि संस्कृतवदन सामर्थ्यम् आगच्छति तर्हि कदापि भवतः कृते संस्कृतं कठिनं प्रौढं न भविष्यति। एकम् उदाहरणं वदामि, तदनन्तरम् अग्रे पुनः विवरणं करोमि। एकः कृषकः, सः तस्य गृहे एका धेनुः आसीत्। धेनु गर्भिणी आसीत्, कालान्तरे वत्सः जातः। गोवत्सः आरम्भदिने प्रायः तस्य भारः 5 kg वा 7 kg भवतु वा 10 kg स्यात्। सः कृषकः प्रथमदिनतः एव गोवत्सं स्कन्धे संस्थाप्य प्रातः प्रातः 4 एकस्य पर्वतस्य आरोहणं करोति। प्रायः तस्मिन् पर्वते 1000 सोपानानि आसन्, ततोपि अधिकानि। तस्य प्रतिदिनस्य नियमः आसीत्, प्रातः उत्तिष्ठति, शौचादिक्रियाद्वारा निवृत्तः भवति, पुनश्च गोवत्सं स्वीकरोति, स्कन्धे संस्थापयति, अनन्तरं पर्वतस्य आरोहणं करोति। निरन्तरम् एतस्मिन् कर्मणि सः रतः आसीत्। 1 वर्षम् अभवत्, वर्षद्वयम् अभवत्, वर्षत्रयम् अभवत्। वयं चिन्तयितुं शक्नुमः यत् गोवत्सस्य भारः प्रतिदिनं नित्यं बहु वेगेन वर्धनं भवति। तस्य भारस्य वर्षत्रये वर्षचतुष्टये अनन्तरं जनाः केचन दृष्ट्वा पृष्टवन्तः, भवान् बहु बलशाली अस्ति, भवान् कथं एतं गोवत्सं स्कन्धे स्थापयति, उपरि पर्यन्तम् आरोहणं करोति, पुनः अधः आगच्छति। एतस्य भारः तु 50 kg तः उपरि अपि अस्ति, ततोपि अधिकम् अस्ति। सः कृषकः वदति, न, तस्य भारः तु इदानीम् अधिकाधिकं 10 किलो परिमितम् अस्ति, नास्ति अधिकं। सर्वे वदन्ति तर्हि भवान् परिमाणमपि न जानाति। विशालवत्सः अस्ति, भवान् एवं स्थापयति, आरोहणं करोति, आगच्छति, किन्तु सः तथापि वदति, न, एतस्य भारः 10 kg स्यात्, अहं बहु भारं न अनुभवामि। तु कारणं जनाः पृष्टवन्तः। तु कारणं नाम एतदेव, सः प्रतिदिनं निरन्तरम् अभ्यासं करोति। निरन्तर अभ्यासकारणेन तस्य भारः निरन्तरं वर्धितं, भारः निरन्तरं वर्धनम् अभवत्, किन्तु तस्य ज्ञानं न अभवत्। एवमेव यदि भवान् निरन्तरं
यः कोऽपि संस्कृतेन सम्भाषणं कर्तुम् आरम्भं करिष्यति तर्हि तस्य कृते ये चतुर्थी विभक्ति पंचमी विभक्ति द्विवचनं मध्यम पुरुष किमपि ज्ञानमेव न भविष्यति। कदा सः वदनस्य आरम्भं करिष्यति तत् काठिन्यं न अनुभविष्यति, किन्तु आरम्भे निश्चयेन सः काठिन्यम् अनुभविष्यति। तस्य कृते यावत् सरलं भवान् कर्तुं शक्नोति तावत् सरलम् अस्माभिः करणीयम्। कस्य संस्कृतं पठितुम् इच्छति, वयं आचार्याणां समीपं प्रेषयामः, सः गच्छति, आचार्यः वदति भवान् पूर्वं रूपाणि रटतु, सः रटति रामः रामौ रामः रामं रामौ रामान् रामेण रामाभ्यां रामये, पुनः हरिः हरि हरया हरिं हरि हरे, एवं सः भिन्न भिन्न रूपाणि रटति। यावत् सः अग्रे गच्छति तावत् पृष्ठतः सर्वं समाप्तं भवति। एवं कृत्वा कृत्वा सः यदा वारं वारं विस्मरणं भवति इति अनभ्यासे विषम विद्या, तर्हि सः कालांतरे वदति ले लो अपनी लटुक कमरिया बहुत नाच नचायो। संस्कृतं बहु कठिनम्, अहं न शक्नोमि। अस्माभिः रटनाभ्यासः न करणीयः। रटनमपि करणीयं चेत् सर्वेषां शब्दरूपाणाम् अनिवार्यता नास्ति। यतोहि सर्वविधशब्दाः सन्ति, अकारान्त पुल्लिङ्गम्, ईकारान्त पुल्लिङ्गम्, उकारान्त पुल्लिङ्ग, ऋकारान्त ऋकारान्त, चकारान्त तकारान्त एवं नकारान्त। वस्तुतः आरम्भे हलन्त शब्दानाम् अथवा एतादृश भिन्न भिन्न शब्दानाम् अनिवार्यता नास्ति। तर्हि केचन वदन्ति अहं तु वदामि केवलं चतुर्विधशब्दाः आवश्यकाः। अकारान्त पुल्लिङ्गम्, आकारान्त स्त्रीलिङ्गम्, ईकारान्त स्त्रीलिङ्गं तथा च अकारान्त नपुंसकलिङ्गम्। एतेषां चतुर्विधशब्दानां यदि भवान् ज्ञानं स्थापयति, ज्ञानं प्राप्नोति, रटति चेत् भवान् सहजतया संस्कृतेन सम्भाषणं कर्तुं शक्नोति। तर्हि केचन प्रश्नान् कुर्वन्ति, तर्हि पाणिनि भिन्न भिन्न शब्दानां निर्माणं व्यर्थम् अस्ति। व्यर्थं नास्ति, तत्र प्रमाणमस्ति अस्माकं कोशः। कोशे यदि भवान् पश्यति तर्हि एतेषां चतुर्विधशब्दानाम् एव प्रयोगः अस्ति। (70% एते एव शब्दाः सन्ति, चतुर्विधशब्दाः। 30% इतरशब्दाः सन्ति, केवलं 30%। तर्हि 30% शब्दानां कृते अस्माभिः 70% यत् ज्ञानम् अर्जयितुं यः चिन्तयति, यस्य विचारः जातः, तस्य नाशः करणीयः वा न। चतुर्विधशब्दान् यदि सः जानाति तर्हि निश्चयेन सः सहजतया सरलतया संस्कृतेन वक्तुं शक्नोति। तर्हि प्रश्नः आयाति, यदि हलन्तशब्दाः सन्ति तेषां कृते अस्माभिः किं करणीयम्? पुल्लिङ्गे इकारान्त शब्दानां विषये अस्माभिः कथं प्रयोगः करणीयः? उकारान्त शब्दानां विषये अस्माभिः प्रयोगः कथं स्यात्? तर्हि पाणिनिः तत्र समासं वदति कुर्वन्तु। तत्र केचन शब्दाः सन्ति, तेषां शब्दानां प्रयोगेण भवान् तान् शब्दान् सरलं कर्तुं शक्नोति। उदाहरणार्थं राजन्। इदानीं राजन् नकारान्तः शब्दः अस्ति। इदानीं नकारान्तः शब्दः राजन् शब्दः बहवः संस्कृतछात्राः वा बहवः संस्कृतशिक्षकाः अपि तस्मिन् काठिन्यम् अनुभवन्ति। तस्य रूपं किञ्चित् कठिनम् अस्ति। तर्हि पाणिनिः वदति राजन् शब्दे यदि भवान् महाशब्दं योजयति पूर्वं
महा प्लस राजा, तर्हि तत्र राजः महाराजः इति रूपं भवति। इदानीं केवलं राजा वदति तो गौरवस्य अनुभवः भवति, महाराजा वदति तदा गौरवस्य अनुभवः भवति। तो महाशब्द यदि भवान् योजयति तर्हि सः शब्दः अकारान्त पुल्लिङ्गवत् भवति। यथा रामः रामौ रामाः, तथैव महाराजः महाराजौ महाराजाः, किन्तु राजन् शब्द तथा न भवति। तो राजा राजानौ राजानः एवं भवति। राजानं राजानौ राज्ञः कठिनं भवति। तर्हि सामान्यजनानां कृते तु एतत् कठिनम् अस्ति। तर्हि तस्य प्रयोगः करणीयः चेत् तत्र विकल्पः कः? तत् सरलीकरणमपि नास्ति, सरलमस्ति। पाणिनि अस्माकं कृते अनुमतिं दत्तवान् अस्ति। पाणिनिनियम विरोधौ परिधौ अथवा नियम विरुद्धं नास्ति। तथैव महोदय शब्दस्य प्रयोगः करणीयः। चिन्तयतु, समाजे कश्चित् रवि भानु एतादृशनामानि भवन्ति। तर्हि रविमहोदयः, कविमहोदयः एवं महोदय शब्द वस्तुतः महोदय शब्दयोजनेन तस्य सम्माननं भवति। अद्यत्वे कलियुगे सम्मानदानं यदि भवान् करोति तर्हि एव भवान् सम्मानं प्राप्तुं शक्नोति। नो चेत् भवान् कियदपि भवता ज्ञानं स्यात्, यदि भवान् समाजाय सम्माननं न ददाति तर्हि भवते अपि कोऽपि न दास्यति। तर्हि महोदय योजनेन क्लेशः अपि नास्ति, सरलता अपि आगच्छति। जनानां तद्भवत् सम्माननमपि भवति। अतः यं कमपि रविमहोदय, कृष्णमहोदय, गोविन्दमहोदय, रमेशमहोदय, कविमहोदय इति प्रयोगं कृत्वा भवान् सर्वविधशब्दान् भवान् पुल्लिङ्गवत् कर्तुं शक्नोति। हाँ, कुत्र महोदय शब्दस्य प्रयोगः न करणीयः। यथा गुरु, गुरु शब्दः उकारान्तः शब्दः, तस्य कृते वरः अथवा वर्यः, वरः नाम श्रेष्ठः। यदि भवान् गुरु महोदय वदति तो समीचीनमस्ति, दोषाय नास्ति, किन्तु गुरु शब्दस्य गरिमा अस्ति, ऋषि शब्दस्य गरिमा अस्ति। अतः गुरुमहोदय ऋषिमहोदय इत्यस्य स्थाने अस्माभिः तेषां शब्दानां गरिमा स्थापनीया, तेषां शब्दानां महत्त्वम् अस्ति। अतः गुरुवरः, वरः शब्दः योजनीयः, वरः नाम श्रेष्ठः। अथवा गुरुवर्यः, गुरुवर्यः इति उकारान्तम् अपि पुल्लिङ्गं भवान् कर्तुं शक्तवान्। अतः गुरुवरः गुरुवरौ गुरुवराः, गुरुवरं गुरुवरौ गुरुवरान्, ऋषिवर्यः ऋषिवर्यौ ऋषिवर्याः, रामवत् अभवत्। स्त्रीलिङ्गे अपि तथैव अस्ति, केवलं पुल्लिङ्गे अस्ति इति नास्ति। तथैव राधा महोदया, उमा महोदया एवं महोदया इत्यादि शब्दानां प्रयोगं, मधु महोदया, एवं कृत्वा सर्वविध शब्दान् भवान् अकारान्त पुल्लिङ्गवत्, आकारान्त स्त्रीलिङ्ग रमावत्, ईकारान्तं तु अस्ति एव, तदपि तद्वत् कर्तुं शक्नोति, रमावत्। नाम एवं भिन्नभिन्नप्रयोगाः सन्ति सरलं कर्तुम्। अस्माभिः एतस्य एव चिन्तनं करणीयं। नाम शब्दानां चयनं तथा च भाषा कथं सरला स्यात्। सुबन्तानां विषये अहम् अद्य उक्तवान्। यत्र 21 kg भारः आसीत्, कथं वयं 10 kg परिमितम् आनीतवन्तः। पुनः द्विवचनस्य स्थाने द्वयम् इति प्रयोगः करणीयः। चतुर्थी विभक्तेः स्थाने कृते शब्दस्य प्रयोगः करणीयः। पंचमी विभक्तेः स्थाने तस् प्रत्ययस्य वा तसिल् प्रत्ययस्य प्रयोगः करणीयः। एवं प्रयोगान् कृत्वा पुनः हलन्त शब्दानां स्थाने एतादृश महोदयः वा वरः वा वर्यः इति शब्दानां समासं कृत्वा वयं सरलं कर्तुं शक्नुमः। एवं सरलं कृत्वा यदि वयं समाजे व्यवहारं कुर्मः तर्हि एव
संस्कृतस्य प्रचारः प्रसारः च भविष्यति। इदानीम् अहम् अग्रे श्वः तिङन्तानां विषये वदिष्यामि। सुप्तिङन्तं पदमिति पाणिनिः वदति। सुबन्तं तिङन्तं मेलयित्वा एव भाषायाः निर्माणं भवति। अद्य सुबन्तविषये अहम् उक्तवान् यत् कथं सुबन्तेषु वयम् एवं कर्तुं शक्नुमः एव विधना। तथैव तिङन्तेषु वयं कीदृशानां लकाराणां, कीदृशानां क्रियापदानां, कीदृशानां यथा परस्मैपदी प्रयोगः करणीयः वा आत्मनेपदी प्रयोगः करणीयः वा, पुनः कर्तरि प्रयोगः करणीयः वा, कर्मणि प्रयोगः करणीयः वा, तत्र 10 लकाराः सन्ति। 10 लकारेषु कति लकाराः अत्यन्ते अनिवार्याः सन्ति, केषां प्रयोगः करणीयः। नाम आरम्भस्तरे एव एतत् सर्वम् अस्माभिः स्वीकरणीयमिति अनिवार्यं नास्ति। अग्रे अग्रे यदा अस्माकम् अभ्यासः भविष्यति तर्हि वयं निश्चयेन सफलाः भविष्यामः। श्वः तृतीयभागे तिङन्तविषये चर्चां करिष्यामः। सर्वेषां श्रोतॄणां कृते नमो नमः, नमस्कारः, पुनर्मिलामः।